अष्टषष्टितमः सर्गः सीता समाश्वासन कथनम्। अताहमुत्तरं देव्या पुनरुक्त स सम्भ्रमः तव स्नेहानरव्याघ्र सौहार्दादनुमान्य वै एवं बहुविधं वाचो रामो दशरथस्त्वया यथा मामाप्नुयाच्छीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीर वसैकाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चाप्यल्पभाग्यायाः सान्निध्यात् तव वानर अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणं गते हि त्वयि विक्रान्ते पुनरागमनाय वै प्रणानामपि सन्देहो मम स्यान्नात्र संशयः तवादर्शनजः शोको भूयो मां परितापयेत् दुःखपराभूतां दुर्गतां दुःखभागिनीम् अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहां त्वत्सहायेषु हर्युक्षेषु हरीश्वर कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्युक्षसैन्यानि तौ वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिः स्याद्वै न ते यस्य वायोर्वा तव वानघ तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं ब्रूहि कार्यविदां वरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेत्तत्स्याद्यशस्करम् यथाहं तस्य वीरस्य वनाद् उपधिना हृता रक्षता तद्भयादेव तदा नार्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवत्याः वशूरस्य तथा त्वम् उपपादय तदर्थोपहितं वाक्यं प्रश्रितं हेतु संहितं निशम्याहं ततः शेषं वाक्यमुत्तरमब्रवम् देवि हर्युक्षसैन्यानाम् ईश्वरप्लवतां वरः सुग्रीवः सत्त्वसम्पन्नस्तवार्ते कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयः स्थिताः येषां नो परिनादस्तान् न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महाभागे वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन् नास्ति सुग्रीवसन्निधौ अहं तावद्ह्यः प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हि इतरे जनाः तदलं परितापेन देवी मन्युर्व्यपैतु ते एकोत्पातेन वै लङ्काम् एष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिघ्नं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारम् उपस्थितम् नकदंश्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानाम् अचिराच्छ्रोष्यसि स्वनम् निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् ततो मया वाग्भिरदीन भाषिणां शिवाभिरिष्टाभिरभिप्रसादिता
जगाम शान्तिं मम मैथिलात्मजा तवापि शोकेन तथाभिपीडिता इति श्रीमद् रामायणे सुन्दरकाण्डे अष्टषष्टितमः सर्गः सुन्दरकाण्डः सम्पूर्णः।